सर्वत्र गोविन्दनामसङ्केर्तनं गोविन्दा गोविन्दा दशकम् एवतिरेण्ड् कं सोतनारदगिराव्रजवासिनं त्वाम् आकर्ण्य दीर्णहृदयसहि कान्तिनेयम् आहूय का मुखमहश्चलतो आनेतु मेन महिनो दहिनाथ चायिन् अक्रोर एष भवतङ्ग्रि परश्चिराय त्वद्दर्शनाक्षममना क्षितिपालपीत्या तस्यान्ययैव पुनरीक्षितुमुद्यतस्त्वा बभार सोऽयं रतेन सुकृतिर्भवतो निवासं कच्छन्मनोरथगनां स्तयिधार्यमाणान् आस्वादयन्मुकुरपाय भयेन दैवम् सम्प्रार्थयन् पति न किञ्चितविव्यजानात् द्रक्ष्यामि वेदसदगीतगदं पुमांसं सं स्प्रक्ष्यामि किं स्वितपि नाम परिष्वजेयं किं वक्ष्यते सकल मां क्व वीक्षितः इत्थं निनायस भवन्मयमेव मार्गम् भूयक्रमादबिबि सन् भवतङ्घ्रिभूतं बृन्दावनम् हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरमवापन पङ्कजाक्ष पश्यन् अवन्तदभवन् विकृतिस्थलानि पां सुष्पवेष्टत भवच्चरणाङ्कितेषु किं भ्रूमहे बहुजनाहि तदाभिजाताः एवं तु भक्तितरला विरला परात्मन् सायं सगोपभवनानि भवच्चरित्र गीतां रसायनानि पश्यन् प्रमोदचरितेव किलोह्यमानो कच्छन् भवद्भवनसन्निधिमन्वर्यासीत् तावत्तदर्शपशुतोह विलोकलोलम् भक्तोत्तमा कदिमिव प्रतिपालयन्तं भूमन् जवन्तमन्तः ब्रह्मानुभूधिरससिन्धुमिवोद्मन्तं सायन्तनाप्लवविशेषविविक्तगात्रौ स्वौ पीतनीलरुचिराम्बरलोपनीयौ नादिप्रपञ्चद्रुतभूषणचारुवेषौ मन्दस्मितार्त्रवदनौ स युवां तदर्श <laughs> दूरात्रतात्समवरुह्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिमतो बहुहन् हर्षान्मिताक्षरगिराकुशलानुयोगी पाणिं प्रगृह्य सपलोतगृहं निनीत नन्देन रमर्चयित्वा तं यातवं तदनुतां निशमय्य वार्ताम् गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथा विरहदेन निशामनैषीः चन्द्रागृहे किमुत चन्द्रभगागृहेणु राधाकृहेणु भवने किमु मैत्रविन्दे दूर्तो विलम्बत इति प्रमदाभिरुचै आशङ्गितो निशिमरुत्पुरनादपायाः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा